स्वामिये नमः द्वितीयग्रन्थं पूजयामि। ओं लोकमात्रे नमः तृतीयग्रन्थं पूजयामि। ओं विश्वजनन्ये नमः चतुर्थग्रन्थं पूजयामि। वरलक्ष्म्यै नमः पंचग्रन्थं समर्पयामि। क्षीरोदरे नमाय नमः षष्ठीग्रन्थं पूजयामि। ओं विश्वसाक्षिये नमः सप्तग्रन्थं पूजयामि। चन्द्रसूर्योदये नमः अष्टपूजा समर्पयामि। वरलक्ष्म्यै नमः नवग्रन्थं पूजयामि। ओं అనితా బయట్రా ఇదిగో రామ్మా పూజది కట్టుకోమ్మా కట్టుకుంటావమ్మా రావాలమ్మా అనకూడదమ్మా చేసి దామ్మా ఏమి దాంట్లో నీకు వచ్చిందా సరే ఎన్ని చుట్టూ పెట్టాలి చుట్టూ ఒకటి ఆ బెలూన్స్ ఎందుకు తీసుకోండి ఆయన అసలుకే అది రోడ్డుగా ఉంది వస్తుందా రాదా అనుకుంటా ఉన్నాను ఎతోన్నది దాని ఓం मुनिगणमण्डित मोक्षप्रदायिनि मञ्जुलवासिनि वेदनुते पङ्कजवासिनि देवसपूजित सद्गुणवर्षिणि सन्तयुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि सदपालय माम् आदिलक्ष्मि नमो नमः ऐकलिकल्मषनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भव मङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनुते मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि शरपालय माम् धन्यलक्ष्मि नमो नमः ॐ जय वर वैष्णवि भार्गवि मन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजित शीघ्रफलप्रददानविकासिनि सहस्रमये भवभयहारिणि पापवियोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मि सदपालय माम् गजलक्ष्मी नमो नमः जय नासिनि कामिनि सर्वफलप्रद सहस्रमये रजगजतुलगपदा समवृत परिजिन मण्डित लोकनुदे हर हर ब्रह्म सुपूजित सेवित तापनिवारिणि पादयुते जय जय हे मधुसूदनकामिनि गजलक्ष्मी सदपालय माम् संतानलक्ष्मी नमो नमः ऐहिकवाहिनि मोहिनि चक्रिनि रागविवर्धिनि गानमये गुणगणवारिधि लोकहितैषिणि सर्वसप्तभूषितगाननुते मनुदुरसुरमानववन्दिते पादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मी सदपालय माम् विजयलक्ष्मी नमो नमः जय कमलासिनि सद्गुणितायिनि ज्ञानविकासिनि ज्ञानमये अनुदिनमर्चित कुङ्कुमधूसरभूषित वासितवर्धनुते कनकधरासुति वैभववन्दित सिंहदेशिकमान्यवदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदपालय माम्